श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीसं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं
भजेन्निशम् श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम् श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीजं श्रीनिवासं भजेन्निशम्